रूट्स ऑफ पुष्कर रिकॉर्ड्स की सभी नई अपडेट्स पाने के लिए चैनल को सब्सक्राइब करें और बेल आइकन दबा दें। ॐ शिवाष्टोत्तरशतनामस्तोत्रम्। ॐ शिवो महेश्वरः शम्भुः पिनाकी शशिशेखरः वामदेवो विरूपाक्षः कपर्दी नीललोहितः शङ्करः शूलपाणिश्च खट्वाङ्गी विष्णुवल्लभः शिपिविष्टोऽम्बिकानाथः श्रीकण्ठो भक्तवत्सलः भवः सर्वस्त्रिलोकेश शितिकण्ठः शिवाप्रियः उग्रः कपालिः कामारी वृन्दकासुरसूदनः गङ्गाधरो ललाटाक्षः कालः कृपानिधिः भीमः परशुहस्तश्च मृगपाणिर्जटाधरः कैलासवासी कवची कठोरस्त्रिपुरान्तकः वृषाङ्को वृषभारूढो भस्मोद्धूलितविग्रहः सामप्रियः स्वरमय त्रयीमूर्तिरनीश्वरः सर्वज्ञः परमात्मा च सोमसूर्याग्निलोचनः हविर्यज्ञमयः सोमः पञ्चवक्त्रः सदाशिवः विश्वेश्वरो वीरभद्रो गणनाथः प्रजापतिः हिरण्यरेता दुर्धर्षो गिरीशो गिरिशो नगः भुजङ्गभूषणो भर्गो गिरिधन्वा गिरिप्रियः कृत्तिवासा पुरारातिर्भगवान् प्रथमाधिपः मृत्युञ्जयः सूक्ष्मतनुर्जगद्व्यापी जगद्गुरुः व्योमकेशो महासेन जनकश्चारुविक्रमः रुद्रो भूतपतिस्ताणुर्हिर्भुज्ञो दिगम्बरः अष्टमूर्तिरनेकात्मा सात्विकः शुद्धविग्रहः शाश्वतः खण्डपरशुर्जपाशविमोचकः बृहः पशुपतिर्देवो महादेवो व्ययप्रभुः कोशदन्तविधव्यग्रो दक्षाध्वरहरोहरः भगनेत्रविदव्यक्तः सहस्राक्षः सहस्रपात् अपवर्गप्रदोऽनन्तस्तारकः परमेश्वरः। इमानि दिव्यनामानि जप्यन्ते सर्वदा मया नामकल्पलतेयं मे सर्वाभीष्टप्रदायिनी नामान्येतानि सुभगे शिवदानि न संशयः। वेद सर्वस्वभूतानि नामान्येतानि वस्तुतः एतानि यानि नामानि तानि सर्वार्थदान्यतः जप्यन्ते सादरं नित्यं मया नियमपूर्वकम्। वेदेषु शिवनामानि श्रेष्ठान्यगहराणि च सन्त्यनन्तानि सुभगे वेदेषु विविधेष्वपि तेभ्यो नामानि संगृह्य कुमाराय महेश्वरः अष्टोत्तरसहस्रं तु नाम्नामुपदिशत्पुरा। इति शिवाष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् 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 मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे। यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं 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 यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ। पापमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव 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 बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ। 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 त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम्। उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। मोक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृतात्। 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 ॐ त्र्यम्बकं यजामहे। सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे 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 सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मोक्षीयमामृतात्। ॐ। बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव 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 बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। तत पाशुपतास्त्रप्राप्तये अर्जुनकृत शिवस्तुतिः। नमो भवाय शर्वाय रुद्राय वरदाय च पशूनां पतये नित्यम् उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय च शान्तये ईशानाय मकुन्नाय नमोऽस्त्वन्धकपातिने कुमारगुरवे तुभ्यं नीलग्रीवाय वेदसे पिनाकिने हविष्याय सत्याय विभवे सदा विलोहिताय धूम्रायं व्याधायं पराजिते नित्यनीलशिखण्डाय शूलिने दिव्यचक्षुषे होत्रे पोत्रे त्रिनेत्राय व्याधाय वसुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते नमो नमस्ते सेव्याय भूतानां प्रभवे सदा ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। नमः सहस्रशिरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो संख्याय कर्मणे। अथ पाशुपतास्त्रप्राप्तये अर्जुनकृत शिवस्तुतिः। नमो भवाय शर्वाय रुद्राय वरदाय च पशूनां पतये नित्यम् उग्राय च कपर्दिने महादेवाय भीमाय त्र्यम्बकाय च शान्तये ईशानाय मकुन्नाय नमोऽस्त्वन्धकपातिने कुमारगुरवे तुभ्यं नीलग्रीवाय वेदसे पिनाकिने हविष्याय सत्याय विभवे सदा विलोहिताय धूम्रायं व्याधायं पराजिते नित्यनीलशिखण्डाय शूलिने दिव्यचक्षुषे होत्रे पोत्रे त्रिनेत्राय व्याधाय वसुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च। विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते। नमो नमस्ते सेव्याय भूतानां प्रभवे सदा। ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च। नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। नमः सहस्रशिरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो संख्याय कर्मणे। अथ पाशुपतास्त्रप्राप्तये अर्जुनकृत शिवस्तुतिः। नमो भवाय शर्वाय रुद्राय वरदाय च पशूनां पतये नित्यम् उग्राय च कपर्दिने। महादेवाय भीमाय त्र्यम्बकाय च शान्तये ईशानाय मखन्नाय नमोऽस्त्वन्धकपातिने। कुमारगुरवे तुभ्यं नीलग्रीवाय वेदसे पिनाकिने भविष्याय सत्याय विभवे सदा। विलोहिताय धूम्रायं व्याधायां पराजिते नित्यनीलशिखण्डाय शूलिने दिव्यचक्षुषे। होत्रे पौत्रे त्रिनेत्राय व्याधाय वसुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च। विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते। नमो नमस्ते सेव्याय भूतानां प्रभवे सदा। ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च। नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। नमः सहस्रशिरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो संख्याय कर्मणे। अथ पाशुपतास्त्रप्राप्तये अर्जुनकृत शिवस्तुतिः। नमो भवाय शर्वाय रुद्राय वरदाय च पशूनां पतये नित्यम् उग्राय च कपर्दिने। महादेवाय भीमाय त्र्यम्बकाय च शान्तये ईशानाय मखन्नाय नमोऽस्त्वन्धकपातिने। कुमारगुरवे तुभ्यं नीलग्रीवाय वेदसे पिनाकिने भविष्याय सत्याय विभवे सदा। विलोहिताय धूम्रायं व्याधायां पराजिते नित्यनीलशिखण्डाय शूलिने दिव्यचक्षुषे। होत्रे पौत्रे त्रिनेत्राय व्याधाय वसुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च। विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते। नमो नमस्ते सेव्याय भूतानां। प्रभवे सदा। ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च। नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। नमः सहस्रशिरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो संख्याय कर्मणे। अथ पाशुपतास्त्रप्राप्तये अर्जुनकृत शिवस्तुतिः। नमो भवाय शर्वाय रुद्राय वरदाय च पशूनां पतये नित्यम् उग्राय च कपर्दिने। महादेवाय भीमाय त्र्यम्बकाय च शान्तये ईशानाय मकुन्नाय नमोऽस्त्वन्धकपातिने। कुमारगुरवे तुभ्यं नीलग्रीवाय वेदसे पिनाकिने भविष्याय सत्याय विभवे सदा। विलोहिताय धूम्रायं व्याधायं पराजिते नित्यनीलशिखण्डाय शूलिने दिव्यचक्षुषे। होत्रे पौत्रे त्रिनेत्राय व्याधाय वसुरेतसे अचिन्त्यायाम्बिकाभर्त्रे सर्वदेवस्तुताय च। विश्वात्मने विश्वसृजे विश्वमावृत्य तिष्ठते नमो नमस्ते सेव्याय भूतानां प्रभवे सदा। ब्रह्मवक्त्राय सर्वाय शङ्कराय शिवाय च। नमोऽस्तु वाचस्पतये प्रजानां पतये नमः। नमः सहस्रशिरसे सहस्रभुजमृत्यवे सहस्रनेत्रपादाय नमो संख्याय कर्मणे। ॐ अस्य श्री शिवसहस्रनामस्तोत्रमन्त्रस्य नारायण ऋषिः श्रीशिवो देवता अनुष्टुप्छन्दः श्रीशिवो बीजं गौरीशक्तिः श्रीशिवप्रीत्यर्थं पाठे विनियोगः। ध्यानम्। ॐ ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवरा भीतिहस्तां प्रसन्नां पद्मासीनं समन्तात् स्तुतममरगणैर्व्याघ्रकृत्तिं वसाना विश्वाद्यं विश्ववन्द्यां निखिलभयहरां पञ्चवक्त्रं त्रिनेत्रां। ॐ नमः पार्वतीपतये हर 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 महादेव शम्भो। वासुदेव उवाच। ततः स प्रयतो भूत्वा मम तात युधिष्ठिर प्राञ्जलिः प्राह विप्रर्षिर्नाम सङ्ग्रहमादितः। उपमन्योर्वाच ब्रह्मप्रोक्तेर्ऋषिर्प्रोक्तेर्वेदवेदाङ्गसम्भवै सर्वलोकेषु विख्यातं स्तुत्यं स्तोष्यामि नामभिः। महद्भिर्विहिते सत्यैः सिद्धैः सर्वार्थसाधकैः ऋषीणां तण्डिना भक्त्या कृतिर्वेदकृतात्मना यथोक्तैः साधुभिः ख्यातिर्मुनिभिस्तत्त्वदर्शिभिः प्रवरं प्रथमं स्वर्ग्यं सर्वभूतहितं शुभम्। श्रुते सर्वत्र जगति ब्रह्मलोकावतारितैः सत्यैस्तत् परं ब्रह्म ब्रह्म प्रोक्तं सनातनं। वक्ष्ये यदुकुलश्रेष्ठ शृणुस्वावहितो मम वर्येणं भवं देवं भक्तस्त्वं परमेश्वरम्। तेन ते श्रावयिष्यामि यत्तत् ब्रह्म सनातनं न शक्यं विस्तरात् कृत्स्नं वक्तुं सर्वस्य केनचित्। युक्तेनापि विभूतीनामपि वर्षशतैरपि यस्यादिर्मध्यमन्तं च सुरैरपि न गम्यते। कस्तस्य शक्नुयाद्वक्तुं गुणान् कार्त्स्नेयमार्दव किं तु देवस्य महत संक्षिप्तार्थपदाक्षरं शक्तिदश्चरितं वक्षे प्रसादात्तस्य धीमतः। अप्राप्य तु ततोऽनुज्ञां न शक्यः स्तोतुमीश्वरः यदा तेनाभ्यनुज्ञातं स्तुतो वै स तदा मया अनादिनिधनस्याहं जगद्योनिर्महात्मनः नाम्नां कञ्चित् समुद्देशं वक्ष्याम्यव्यक्तयोनिनः। वरदस्य वरेण्यस्य विश्वरूपस्य धीमतः शृणु नाम्नां चयं कृष्ण यदुक्तं पद्मयोनिना। दशनामसहस्राणि यान्याह प्रपितामह तानि निर्वत्य मनसा दध्नो घृतमिवोद्धृतम्। गृहैस्सारं यथा हेम पुष्पसारं यथा मधु घृतात्सारं यथा मण्डस्तथैतत्सारमुद्धृतं। सर्वपापापहमिदं चतुर्वेदसमन्वितं प्रयत्नेनाधिगन्तव्यं धार्यं च प्रियदात्मना। माङ्गल्यं पौष्टिकं चैव रक्षोघ्नं पावनं महत्। इदं भक्ताय दातव्यं श्रद्धानास्तिकाय च नाश्रद्धानरूपाय नास्तिकाय जिदात्मने। यश्चाभ्यसूयते देवं कारणात्मानमीश्वरं स कृष्णनरकं याति सह पूर्वे सहात्मजैः। इदं जप्यमिदं ज्ञानं रहस्यमिदमुत्तमं यं ज्ञात्वा अन्तकालेऽपि गच्छेद परमां गतिं। पवित्रं मङ्गलं मेद्यं कल्याणमिदमुत्तमम्। इदं ब्रह्मा पुरा कृत्वा सर्वलोकपितामह सर्वस्तवानां राजत्वे दिव्यानां समकल्पयत्। तदा प्रभृति चैवायमीश्वरस्य महात्मनः स्तवराज इति ख्यातो जगत्यमरपूजितः। ब्रह्मलोकादयं स्वर्गे स्तवराजोऽवतारितः। यतस्तण्डिः पुरा प्राप तेन तण्डीकृतोऽभवत्। स्वर्गाच्चैवात्र भूर्लोकं तण्डिनायवतारितः। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं निगदिष्ये महाबाहो स्तवानामुत्तमं स्तवं। भ्रमणामपि यद्ब्रह्म पराणामपि यत्परं तेजसामपि यत्तेजस्तपसामपि यत्तपः। शान्तानामपि यः शान्तो द्युतीनामपि या द्युतिः। दान्तानामपि यो दान्तो धीमतामपि या च धी। देवानामपि यो देव ऋषीणामपि यः ऋषिः। यज्ञानामपि यो यज्ञः शिवानामपि यः शिवः। रुद्राणामपि यो रुद्रप्रभा प्रभवतामपि योगिनामपि यो योगी कारणानां च कारणं। यतो लोकः सम्भवन्ति न भवन्ति यतः पुनः। सर्वभूतात्मभूतस्य हरस्यामित तेजसः। अष्टोत्तरसहस्रं तु नाम्नां सर्वस्य मे शृणु। यच्छ्रुत्वा मनुजव्याघ्र सर्वान् कामानवाप्स्यसि। स्थिरः प्रभुर्भीमः प्रवरो वरदो वरः। सर्वात्मा सर्वविख्यातः सर्वशर्वकरो भवः। जटी चर्मी शिखण्डी च सर्वाङ्गः सर्वभावनः। हरश्च हरिणाक्षश्च सर्वभूतहरप्रभुः। प्रवृत्तिश्च निवृत्तिश्च नियतः शाश्वतो ध्रुवः। श्मशानवासी भगवान् खचरो गोचरोर्दनः। अभिवाद्यो महाकर्मा तपस्वी भूतभावनः। उन्मत्तवेषप्रच्छन्नः सर्वलोकप्रजापतिः। महारूपो महाकायो वृषरूपो महायशः। महात्मा सर्वभूतात्मा विश्वरूपो महानुः। लोकपालोऽन्तर्हितात्मा प्रसादो हयगर्दभिः। पवित्रं च महांश्चैव नियमो नियमाश्रितः। सर्वकर्मा स्वयंभूत आदिरादिकरो निधिः। सहस्राक्षो विशालाक्षः सोमो नक्षत्रसाधकः। चन्द्रः सूर्यः शनिः केतुर्गृहो गृहपतिर्वरः। त्रिरत्र्या नमस्कर्ता मृगबाणार्पणो नगः। महातपा घोरतपा अदिनो दीनसाधकः। संवत्सरकरो मन्त्रप्रमाणं परमं तपः। योगी योज्यो महाबीजो महारेता महाबलः। सुवर्णरेतः सर्वज्ञः सुबीजो बीजवाहनः। दशबाहुस्त्वनिमिषो नीलकण्ठ उमापतिः। विश्वरूपः स्वयं श्रेष्ठो बलवीरो बलो गणः। गणकर्ता गणपतिर्दिग्वासा काम एव च। मन्त्रवित्परमो मन्त्र सर्वभावकरो हरः। कमण्डलोधरो धन्वी बाणहस्तकपालवान्। ऐशनी शतघ्नी खड्गी पट्टिशी चायुधी महान्। कमण्डलुधरो धन्वी बाणहस्तकपालवान्। ऐशनी शतघ्नी खड्गी पट्टिशी चायुधी महान्। स्रुवहस्तः सुरूपश्च तेजस्तेजकरो निधिः। उष्णीषी च सुवक्त्रश्च उदग्रो विनतस्तथा। दीर्घश्च हरिकेशश्च सुतीर्थः कृष्ण एव च। शृगालरूपः सिद्धार्थो मुण्डः सर्वशुभङ्करः। अजश्च बहुरूपश्च गन्धधारी कपर्द्यपि। ऊर्ध्वरेता ऊर्ध्वलिङ्गम् ऊर्ध्वशायी नवस्थलः। त्रिजटी चीरवासाश्च रुद्रसेनापतिर्विभुः। अहश्चरो नक्तञ्चर तिग्ममन्युः सुवर्चसः। गजः दैत्यः कालो लोकधाता गुणाकरः। सिंहशार्दूलरूपश्च आर्द्रचर्माम्बरावृतः। आलयोगी महानादः सर्वकामश्चतुष्पथः। निशाचरः प्रेतचारी भूतचारी महेश्वरः। बहुभूतो बहुधरः स्वर्भानुरमितो गतिः। नृत्यप्रियो नित्यनर्तो नर्तकः सर्वलालसः। घोरो महातपापाशो नित्यो गिरिरुहो नवः। सहस्रहस्तो विजयो व्यवसायो यतन्द्रितः। अदर्शनो दर्शनात्मा यज्ञः कामनाशकः। दक्षयागापहारी च सुसहो मध्यमस्तथा। तेजोपहारी बलः मुदितोऽर्थोर्जितो वरः। गम्भीरघोषो गम्भीरो गम्भीरबलवाहनः। न्यग्रोधरूपो न्यग्रोधो वृक्षकर्णस्थितिर्विभुः। सुतीक्ष्णदशनश्चैव महाकायो महाननः। विश्वक्सेनो हरिर्यज्ञः संयुगापीडवाहनः। तीक्ष्णतापश्च हर्यश्व सहायकर्मकालवित्। विष्णुप्रसादितो यज्ञः समुद्रो वडवामुखः। हुताशनसहायश्च प्रशान्तात्मा हुताशनः। उग्रतेजा महातेजा जन्यो विजयकालवित्। ज्योतिषामयनं सिद्धिः सर्वविग्रह एव च। शिखी मुण्डी जटी ज्वाली मूर्तिजो मूर्धगोब्बली। वेणवी प्रणवी ताली खली कालकटङ्कटः। नक्षत्रविग्रहमतिर्गुणबुद्धिर्लयोगमः। प्रजापतिर्विश्वबाहुर्विभागः सर्वगोमुखः। विमोचनः सुतरणो हिरण्यकवचोद्भवः। मेढ्रजो बलचारी च महीचारी श्रुतस्तथा। सर्वतूर्यनिनादी च सर्वातोद्यपरिग्रह। व्यालरूपो गुहावासी गुहो माली तरङ्गवित्। त्रिदशस्त्रीकालदृक् कर्म सर्वबन्धविमोचनः। बन्धनस्त्वसुरेन्द्राणां युधि शत्रुविनाशनः। साङ्ख्यप्रसादो दुर्वासः सर्वसाधुनिषेवितः। प्रस्कन्दनो विभागज्ञो तुल्यो यज्ञविभागवित्। सर्ववासः सर्वचारी दुर्वासावासवमरः। हैमो हेमकरो यज्ञः सर्वधारी धरोत्तमः। लोहिताक्षो महाक्षश्च विजयाक्षो विशारदः। सङ्ग्रहो निग्रहकर्ता सर्वचीरनिवासनः। मुख्यो मुख्यश्च देहश्च काहलिः सर्वकामदः। सर्वकालप्रसादश्च सुबलो बलरूपधृक्। सर्वकामवरश्चैव सर्वतोमुखः। आकाशनिर्विरूपश्च निपातीयवशखगः। रौद्ररूपोऽंशुरादित्यो बहुरश्मिसुवर्चसी। वसुवेगो महावेगो मनोवेगो निशाचरः। सर्ववासी श्रेयावासी उपदेशकरो करः। मुनिरात्मनिरालोकः संभग्नश्च सहस्रदः। पक्षी च पक्षरूपश्च अतिदीप्तो विशाम्पतिः। उन्मादो मदनः कामो यश्वत्थोऽर्थकरो यशः। वामदेवश्च वामश्च प्राग्दक्षिणश्च वामनः। सिद्धयोगी महर्षिश्च सिद्धार्थसिद्धसाधकः। भिक्षुश्च भिक्षुरूपश्च विपणो मृदुरव्ययः। महासेनो विशाखश्च षष्टिभागो गवाम्पतिः। वज्रहस्तश्च विष्कम्भिः चमुस्तम्भन एव च। वृत्तावृत्तकरस्तालो मधुर्मधुकलोचनः। वाचस्पत्यो वाजसनो नित्यमाश्रमपूजितः। ब्रह्मचारी लोकचारी सर्वचारी विचारवित्। ईशान ईश्वरः कालो निशाचारी पिनाकवान्। निमितस्थो निमित्तं च नन्दिर्नन्दिकरो हरिः। नन्दीश्वरश्च नन्दी च नन्दनो नन्दिवर्धनः। भगहारी निहन्ता च कालो ब्रह्मा पितामहः। चतुर्मुखो महालिङ्गश्चारुलिङ्गस्तथैव च। लिङ्गाध्यक्षः सुराध्यक्षो योगाध्यक्षो युगावः। बीजाध्यक्षो बीजकर्ता अध्यात्मानुगतो बलः। इतिहासः सकल्पश्च गौतमोत्तनिशाकरः। दम्बो यदम्बो वैदम्बो वश्यो वशकरः कलिः। लोककर्ता पशुपतिर्महाकर्ता यनोषधः। अक्षरं परमं ब्रह्म बलवच्चक्र एव च। नीतिर्यनीतिः शुद्धात्मा शुद्धो मान्यो मुगतागतः। बहुप्रसादः सुस्वप्नो दर्पणोत्तत्वमित्रजित्। वेदकारो मन्त्रकारो विद्वान् समरमर्दन। महामेघनिवासी च महाघोरो वशीकरः। अग्निज्वालो महाज्वालो अतिधूम्रो हुतौ विधिः। वृष्णः शङ्करो नित्यं वर्चस्वी धूमकेतनः। नीलस्तताङ्गुलुब्धश्च शोभनो निरवग्रह। स्वस्तिदः स्वस्तिभावश्च भागी भागकरो लघुः। उत्सङ्गश्च महाङ्गश्च महागर्भपरायणः। कृष्णवर्णः सुवर्णश्च इन्द्रियं सर्वदेहिनां। महापादो महाहस्तो महाकायो महायशः। महामूर्धा महामात्रो महानेत्रो निशालयः। महान्तको महाकर्णो महोष्टश्च महाहनुः। महानासो महाकम्बुर्महाग्रीवः श्मशानभाग्। महावक्षा महौरस्को यन्तरात्मा मृगालयः। लम्बनो लम्बितोष्टश्च महामायपयोनिधिः। महादन्तो महादंष्ट्रो महाजिह्वो महामकः। महानखो महारोमा महाकोशो महाजटः। प्रसन्नश्च प्रसादश्च प्रत्ययोगिरिसाधनः। स्नेहनो स्नेहनश्चैव अजितश्च महामुनिः। वृक्षाकारो वृक्षकेतुरनलो वायुवाहनः। गण्डलीमेरुधामा च देवाधिपतिरेव च। अथर्वशीर्षसामास्य ऋक्सहस्रामिते क्षणः। यजुः पादभुजो कुज्यः प्रकाशो जङ्गमस्तथा। अमोघार्थप्रसादश्च अभिगम्य सुदर्शनः। उपकारः प्रियः सर्वः कनककाञ्चनाच्छविः। नाभिर्नन्दिकरो मावः पुष्करस्तपतिः स्थिरः। द्वादशस्रासनश्चाध्यो यज्ञो यज्ञसमाहितः। नक्तं कलिश्च कालश्च मकरकालपूजितः। सगणो गणकारश्च भूतवाहनसारथिः। भस्मशयो भस्मगोप्ता भस्मभूतस्तरुगणः। लोकपालस्तथा लोको महात्मा सर्वपूजितः। शुक्लश्रीशुक्लः सम्पन्नः शुचिर्भूतनिषेवितः। आश्रमस्थः क्रियावस्तो विश्वकर्ममतिवरः। विशालशाकस्ताम्रोष्टो जम्बुजालसुनिश्चलः। कपिलः कपिशः शुक्ल आयुष्येव परोपरः। गन्धर्वो यदितिस्तार्क्ष सुविज्ञेयसुशारदः। परश्वधायुधो देवो अनुकारी सुबान्धवः। तुम्बवीणो महाक्रोध ऊर्ध्वरेदा जलेशयः। उग्रो वञ्चकरो वञ्चो वञ्चनादो यनिन्दितः। सर्वाङ्गरूपो मायावी सुरदो यनिलो नलः। बन्धनो बन्धकर्ता च सुबन्धनविमोचनः। सयज्ञारिः सकामारिर्महादंष्ट्रो महायुधः। बहुधा निन्दितः शर्वः शङ्करः शङ्करोद्धनः। अमरेशो महादेवो विश्वदेवसुरारिः। अहिर्बुध्न्यो नीलाभश्च चेकितानो हविस्तथा। अजेकपाच्च कापाली त्रिशङ्कुरजितः शिवः। धन्वन्तरिर्धूमकेतुः स्कन्दो वैश्रवणस्तथा। धाता शक्रश्च विष्णुश्च मित्रस्त्वष्टा ध्रुवोदरः। प्रभावः सर्वगो वायुर्अर्यमा सविता रविः। उशङ्कुश्च विधाता च मान्धाता भूतभावनः। विभुर्वर्णव विभावी च सर्वकामगुणावः। पद्मनाभो महागर्भश्चन्द्रवक्त्रो नीलो नलः। बलवांशोपशान्तश्च पुराणपुण्यचञ्चुरी। कुरुकर्ता कुरुवासी कुरुभूतो गुणोषधः। सर्वाश्रयो सर्वचारी सर्वेषां प्राणिनां पतिः। देवदेवः सुखासक्तः सदसत्सर्वरत्नवित्। कैलासगिरिवासी च हिमवद्गिरिसंश्रयः। कूलहारी कूलकर्ता बहुविद्यो बहुप्रदः। वणिजो वर्धकी वृक्षो बकुलश्चन्दनश्चदः। सारग्रीवो महाजत्रुरलोलश्च महौषधः। सिद्धार्थकारि सिद्धार्थश्चन्दो व्याकरणोत्तरः। सिंहनादः सिंहदंष्ट्रः सिंहगः सिंहवाहनः। प्रभावात्मा जगत्कालस्थालो लोकहितस्तरुः। सारङ्गो नवचन्द्राङ्गः केतुमाली सभावनः। भूतालयो भूतपतिरहोरात्रमनिन्दितः। वाहिता सर्वभूतानां निलयश्च विभुर्भवः। अमोघः संयतो यश्वो भोजनप्राणधारणः। धृतिमान् मतिमान् दक्षः सत्कृतश्च युगाधिपः। गोपालिर्गोपतिर्ग्रामो गोचर्मवसनो हरिः। हिरण्यबाहुश्च तथा गुहापालप्रवेशिनां। प्रकृष्टारिर्महाहर्षो जितकामो जितेन्द्रियः। गान्धारश्च सुवासश्च तपःसक्तो रतिर्नरः। महागीतो महानृत्यो यप्सरो गणसेवितः। महाकेतुर्महाधातुरनेकसानुरश्चलः। आवेदनीय आदेशः सर्वगन्धसुखावः। तोरणस्तारणो वातपरिधिपतिखेचरः। संयोगो वर्धनो वृत्तो अतिवृद्धो गुणाधिकः। नित्य आत्मसहायश्च देवासुरपतिपतिः। युक्तश्च युक्तबाहुश्च देवो दिवि सुपर्वणः। आषाढश्च सुषाढश्च ध्रुवोदहरिणो हरः। वपुरावर्तमानेभ्यो वसुश्रेष्ठो महात्पतः। शिरोहारी विमर्शश्च सर्वलक्षणलक्षितः। अक्षश्च रथयोगी च सर्वयोगी महाबलः। समाम्नायो समाम्नायस्तीर्थदेवो महारथः। निर्जीवो जीवनो मन्त्रशुभाक्षो बहुकर्कशः। रत्नप्रबोधो रत्नाङ्गो महार्णवनिपानवित्। मूलं विशालो ह्यमृतो व्यक्ताव्यक्तस्तपोनिधिः। आरोहणो अधिरोहश्च शीलधारी महायशः। सेनाकल्पो महाकल्पो योगो युगकरो हरिः। युगरूपो महारूपो महानागहनो वदः। न्यायनिर्वपणः पादः पण्डितो यचलोपमः। बहुमालो महामालः शशिहरसुलोचनः। विस्तारो लवणः कूपस्त्रियुगः सफलोदयः। लोचनो विषण्णाङ्गो मणिविद्दो जटाधरः। बिन्दुर्विसर्गः सुमुखः शरः सर्वायुधः सः। निवेदनः सुखाजातः सुगन्धारो महाधनुः। गन्धपाली च भगवानुत्थानः सर्वकर्मणां। मन्थानो बहुलो वायुः सकलः सर्वलोचनः। तलस्तालकरस्ताली ऊर्ध्वसंहननो महान्। छत्रं सुछत्रो विख्यातो लोकः सर्वाश्रयः क्रमः। मुण्डो विरूपो विकृतो दण्डी विकुर्वणः। हर्यक्ष कुकुवो वज्री शतजिह्वसहस्रपात्। सहस्रमूर्धा देवेन्द्रः सर्वदेवमयो गुरुः। सहस्रबाहुः सर्वाङ्ग शरण्यः सर्वलोककृत्। पवित्रं त्रिककोन्मन्त्रः। कनिष्ठः कृष्णपिङ्गलः। ब्रह्मदण्डविनिर्माता शतघ्नीपापशक्तिमान्। पद्मगर्भो महागर्भो ब्रह्मगर्भो जलोद्भवः। गभस्तिर्ब्रह्मकृद्ब्रह्मी ब्रह्मविद्ब्राह्मणो गतिः। अनन्तरूपो नैकात्मा तिग्मतेजा स्वयंभुवः। ऊर्ध्वगात्मा पशुपतिर्वातरांहा मनोजवः। चन्दनी पद्मनालाग्र सुरभ्यत्तरुणो नरः। कर्णिकार महास्रग्वी नीलमौलिपिनाकधृत्। उमापतिरुमाकान्तो जाह्नवी त्रुधुमाधव। वरो वराहो वरदो वरेण्यः सुमहास्वनः। महाप्रसादो दमनः शत्रुः श्वेतपिङ्गलः। पीतात्मा परमात्मा च प्रयतात्मा प्रदानधृत्। सर्वपार्श्वमुखस्त्रक्षो धर्मसाधारणो वरः। चराचरात्मा सूक्ष्मात्मा अमृतो गोवृषेश्वरः। साध्यर्षिर्वसुरादित्यो विवस्वान् सवितामृतः। व्यासः सर्गः संक्षेपो विस्तरपर्ययो नरः। ऋतुः संवत्सरो मासः पक्षः संख्या समापनः। कलः काष्ठा लवा मात्रा मुहूर्ताः क्षपाक्षणः। विश्वक्षेत्रं प्रजाबीजं लिङ्गमाद्यस्तु निर्गमः। सत्सद्व्यक्तमव्यक्तं पिता माता पितामहः। स्वर्गद्वारं प्रजाद्वारं मोक्षद्वारं त्रिविष्टपं। निर्वाणं निर्ह्लादनश्चैव ब्रह्मलोकपरागतिः। देवासुरविनिर्माता देवासुरपरायणः। देवासुरगुरुर्देवो देवासुरनमस्कृतः। देवासुरमहामात्रो देवासुरगणाश्रयः। देवासुरगणाध्यक्षो देवासुरगणाग्रणिः। देवातिदेवो देवर्षिर्देवासुरवरप्रदः। देवासुरेश्वरो विश्वो देवासुरमहेश्वरः। सर्वदेवमयो चिन्त्यो देवतात्मात्मसम्भवः। उद्भित्तत्रिविक्रमो वैद्यो विरजो नीरजोऽमरः। ईड्यो हस्तीश्वरो व्याघ्रो देवसिंहो नरर्षभः। विबुधोऽग्रवरः सूक्ष्मः सर्वदेवस्तपोमयः। सुयुक्तशोभनो वज्री प्रासानां प्रभुवव्ययः। गुहकान्तो निजः सर्गः पवित्रं सर्वपावनः। शृङ्गी शृङ्गप्रियो बभ्रो राजराजो निरामयः। अभिरामः सुरगणो विरामः सर्वसाधनः। ललाटाक्षो विश्वदेवो हरिणो ब्रह्मवर्चसः। स्थावराणां पतिश्चैव नियमेन्द्रियवर्धनः। सिद्धार्थसिद्धभूतार्थो चिन्त्यः सत्यव्रतः शुचिः। वृतादिवः परं ब्रह्म भक्तानां परमागतिः। विमुक्तो मुक्ततेजाश्च श्रीमान् श्रीवर्धनो जगत्। फलश्रुतिः। यथा प्रदानं भगवानीति भक्त्या स्तुतो मया। यन्न ब्रह्मादयो देवा विदुस्तत्त्वेन नर्शय। स्तोतव्यमर्चं वन्द्यं च कः स्तोष्यति जगत्पतिं। भक्त्या त्वेमं पुरस्कृत्य मया यज्ञपतिर्विमुः। ततोऽभ्यनुज्ञां सम्प्राप्य स्तुतो मतिमतां वरः। शिवमेभिः स्तुवन् देवं नामभिः पुष्टिवर्धनः। नित्ययुक्तः शुचिर्भक्तः प्राप्नोत्यात्मानमात्मना। एतद्धि परमं ब्रह्म परं ब्रह्माधिगच्छति। ऋषयश्चैव देवाश्च स्तुवन्त्येतेन तत्परं। स्तूयमानो महादेवस्तुष्यते नियतात्मभिः। भक्तानुकम्पे भगवानात्मसंस्थाकरो वभुः। तथैव च मनुष्येषु ये मनुष्या प्रधानतः। आस्तिका श्रद्धानाश्च बहुभिर्जन्मभिस्तवे। भक्त्या यन्यन्यमीशानं परं देवं सनातनं। कर्मणा मनसा वाचा भावेनामिततेजसः। शयाना जाग्रमाणाश्च व्रजन्नोपविशंस्तथा। उन्मिषन्निमिषञ्चैव चिन्तयन्तः पुनः पुनः। शृण्वन्तः श्रावयन्तश्च कथयन्तश्च ते भवम्। स्तुवन्तः स्तूयमानाश्च स्तुष्यन्ति च रमन्ति च। जन्मकोटिसहस्रेषु नानासंसारयोनिषु। जन्तोर्विगतपापस्य भवे भक्तिप्रजायते। उत्पन्ना च भवे भक्तिरनन्या सर्वभावत। भाविनः कारणे चास्य सर्वयुक्तस्य सर्वथा। एतद्देवेषु दुष्प्रापं मनुष्येषु न लभ्यते। निर्विघ्ना निश्चला रुद्रे भक्तिरव्यभिचारिणे। तस्यैव च प्रसादेन भक्तिरुत्पद्यते नृणाम्। येन यान्ति परां सिद्धिं तद्भागवत चेतस। ये सर्वभावानुगतः प्रपद्यन्ते महेश्वरां प्रपन्नवत्सलो देव संसारात्तान् समुद्धरेत्। एवमन्ये विकुर्वन्ति देवा संसारमोचनां मनुष्याणां मृते देवं नान्या शक्तिस्तपोबलम्। इति तेनेन्द्रकल्पेन भगवान् सदसत्पतिः कृतिवासा सुधकृष्णतण्डिना शुभबुद्धिना स्तवमेतं भगवतो ब्रह्म स्वयमधारयत्। ईयते च सबुध्येत् ब्रह्म शङ्करसन्निधौ। इदं पुण्यं पवित्रं च सर्वदा पापनाशनं योगदं मोक्षदं चैव स्वर्गदं तोषदं तथा। एवमेतत् पठन्ते य एकवत्या तु शङ्करं या गतिः साङ्ख्ययोगानां व्रजन्ते तां गतिं तदा। स्तवमेतं प्रयत्नेन सदा रुद्रस्य सन्निधौ अब्दमेकं चरेद्भक्तः प्राप्नुयादीप्सितं बलं। स्वर्गमारोग्यमायुष्यं धन्यं वेदेन संमितं नास्य विघ्नं विकुर्वन्ति दानवा यक्षराक्षसः। पिशाचा यातु दानावा गुह्यका भुजगा अपि। यः पठेत् शुचि पार्थ ब्रह्मचारी जितेन्द्रियः अभग्नयोगो वर्षं तु सौष्वमेधफलं लभेत्। इति श्रीमहाभारते अनुशासनपर्वणि शिवसहस्रनामस्तोत्रं सम्पूर्णम्। श्रीशिवार्पणमस्तु। ॐ नमः शिवाय। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। भवं भवानी सहितं नमामि। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। भवं भवानी सहितं नमामि। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। भवं भवानी सहितं नमामि। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। भवं भवानी सहितं नमामि। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। भवं भवानी सहितं नमामि। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। भवं भवानी सहितं नमामि। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि। भवं भवानी सहितं नमामि। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि भवं भवानी सहितं नमामि। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि भवं भवानी सहितं नमामि। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि भवं भवानी सहितं नमामि। कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवं भवानी सहितं नमामि भवं भवानी सहितं नमामि। जो कर्पूर जैसे गौर वर्ण वाले हैं, करुणा के अवतार हैं, संसार के सार हैं और भुजंगों का हार धारण करने वाले हैं, वे भगवान शिव माता भवानी सहित मेरे हृदय में सदैव सदैव निवास करें और उन्हें मेरा नमन है।